वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः। अत्र समुपस्थितान् पूज्यान् आचार्यान् श्री विष्णुकांत पांडेय महोदयान् प्रणम्य आचार्यां किरणकिंची महोदयां नमस्कृत्य अन्यान् सर्वांच नमस्कृत्य यथामति वयं प्रौढ़ मनोरमा ग्रंथम आश्रित्य विचारयामः। अस्माभिः आदेश प्रत्ययोः इति सूत्रस्य मूलं, पुनः शब्दरत्ने यः विचारः अस्ति तत् पठितम्। अद्य सर्वादीनि सर्वनामानि इति सूत्रं विचारयामः। इदं संज्ञासूत्रम्। अत्र द्वे पदे स्तः, सर्वादीनि इति प्रथमान्तं पदं, सर्वनामानि इदमपि प्रथमान्तं पदम्। सामान्येन अर्थः क्रियते चेत् सर्वादीनि सर्वनामसंज्ञानि स्युः इति सूत्रार्थः समायाति। सर्वादीनि इति पदस्य अर्थः कः? तर्हि सर्वादिपदं समस्तमस्ति, अत्र च बहुव्रीहिः समासः अस्ति। सर्वः आदिः एषां, ते इति उच्यते चेत् सर्वादयः इति स्यात्, सर्वादीनि इति अस्ति, अतः सर्वः आदिः एषां, तानि सर्वादीनि। तर्हि वस्तुतः अयं सर्वादिशब्दः समुदायस्य वाचकः अस्ति। सर्वादि गणस्य वाचकः अस्ति न वा? अतः समूहवाचकाः ये शब्दाः सन्ति तेभ्यः एकवचनं भवेत्, अतः सर्वादि इति प्रयोगः कार्यः आसीत्, किन्तु सर्वादीनि इति बहुवचनस्य प्रयोगः कृतः। कथं? तर्हि लघुशब्देन्दुशेखरे आचार्यैः नागेशभट्टैः उक्तम्, उद्भूतावयवभेदविवक्षा प्रकृते अस्ति, समुदायवाचकाः ये शब्दाः भवन्ति, तत्र समुदायः तु एकः भवति, समुदायगतसंख्या विवक्षिता भवति चेत् एकवचनं भवति, समुदायस्य अवयवानां संख्या विवक्षिता अस्ति चेत् बहुवचनं भवति। अत्र अवयवगतसंख्या विवक्षिता अस्ति, अवयवगतसंख्या उद्भूता अस्ति, अतः अत्र बहुवचनस्य प्रयोगः विद्यते। कथम् अवयवगतसंख्या उद्भूता अस्ति? अवयवगतसंख्यायाः उद्भूतरूपेण अत्र प्रतीतिः अपेक्षिता अस्ति, तस्य किं फलम्? तर्हि समुदायस्य सर्वनाम संज्ञा अपेक्षिता नास्ति। सर्व विश्व उभ उभय डतर डतम अन्य अन्यतर इत्यादि यः समुदायः अस्ति तस्य समुदायस्य सर्वनाम संज्ञा अपेक्षिता। समुदायस्य सर्वनाम संज्ञायाः किं फलम्? किमपि फलं नास्ति। समुदायस्य कुत्रचित् युगपत् प्रयोगः अस्ति वा? तस्मात् समुदायघटकानां प्रत्येकम् अवयवानां सर्वनाम संज्ञा अपेक्षिता अस्ति, अतः अवयवानां प्राधान्यसूचनाय अत्र अवयवगतसंख्या विवक्षिता अस्ति, अत एव अत्र बहुवचनस्य प्रयोगः अस्ति। ततश्च सर्वशब्दघटितः यः समुदायः अस्ति
तद घटकानां प्रत्येकं सर्वादि शब्दानां अनेन सूत्रेण सर्वनाम संज्ञा भवति। अवगतम्? सत्यम सत्यम इत्युक्ते सर्व घटकस्य सकारस्य सर्वनाम संज्ञा भवान् इच्छति। पश्यतु, मनुष्याणां समुदायः अस्ति, तस्य अवयवः कः भवति? मनुष्यः भवति, तस्य हस्तादिकं न भवति। हस्तस्य अवयवः के? तर्हि अङ्गुल्यः। तत्र नखः हस्तस्य अवयवः नास्ति, सः अवयवस्य अवयवः अस्ति। अतः प्रत्येकं वर्णस्य सर्वनाम संज्ञा न भवति। पुनः इयम् अनवर्था संज्ञा अस्ति, अतः यत्र सर्वार्थवाचकत्वं तस्यैव सर्वनाम संज्ञा भवति। सत्यं, सः विचारः अस्ति, तस्य परिष्कारः क्रियते, करिष्यामः। घटकत्वं कस्य भवति इति विचारः भविष्यति। एवं च सर्वादीनि सर्वनामानि इत्यस्य सर्वादि गण पठित ये शब्दाः सन्ति तेषां सर्वनाम संज्ञा भवति इति सूत्रस्य अर्थः। प्रत्येकम् अवयवस्य सर्वनाम संज्ञा अत्र अपेक्षिता अस्ति, कुतः समुदायस्य संज्ञाकरणे किमपि फलं नास्ति इति सूचयितुमेव अत्र बहुवचनस्य प्रयोगः कृतः। सर्वादीनि इति पदे बहुव्रीहिः समासः विद्यते। सर्वः आदि, येषां तानि सर्वादीनि। तर्हि बहुव्रीहिः समासः अन्यपदार्थस्य वाचकः भवति। अनेकमन्यपदार्थे इत्यनेन अन्यपदार्थे विद्यमानम् अनेकं सुबन्तं सर्वना बहुव्रीहिः संज्ञं भवति। तस्मात् अयं बहुव्रीहिः समासः अन्यपदार्थस्य वाचकः भवति। समस्यमानपदानां यः अर्थः अस्ति तस्य बहुव्रीहौ प्रतीतिः न भवति। चित्रगुम् आनय, चित्रगुम् इति कश्चित् वदति, तर्हि वयं गाम् आनयामः अथवा चित्रगवां यः स्वामी अस्ति तम् आनयामः। तर्हि समस्यमा चित्रगुम् आनय इति उच्यते चेत् गवाम् आनयनं केनापि न क्रियते, अपि तु तादृशगवानां यः गवां भवति गवानं वा, तर्हि तादृशगवां यः स्वामी अस्ति तस्य आनयनं क्रियते। एवं च बहुव्रीहिसमासे समस्यमानपदानां यः अर्थः अस्ति तस्य बोधः न भवति, अपि तु तत्सम्बन्धिनः कस्यचित् अन्यस्य अर्थस्य प्रतीतिः भवति। पीताम्बरम् आनय इति उच्यते चेत् पीतम् अम्बरम् आनीयते वा? तर्हि तादृश अम्बरवान् यः पुरुषः अस्ति सः पुरुषः आनीयते। एवं च सर्वादीनि सर्वनामानि इति सूत्रेण विश्व उभय इत्यादि शब्दानां तु सर्वनाम संज्ञा स्यात्, किन्तु सर्वशब्दस्य सर्वनाम संज्ञा न स्यात्। कुतः? सर्वशब्दः तु वृत्तौ विद्यते, सः अन्यपदार्थः नास्ति, समस्यमानपदस्य अर्थः अस्ति। अतः सर्वादयः के? तर्हि विश्वादयः सर्वादिपदेन ग्राह्याः भविष्यन्ति, सर्वादिपदेन सर्वशब्दस्य ग्रहणं न भविष्यति। ततश्च सर्व इत्यस्य सर्वनाम संज्ञा न स्यात्, किन्तु सर्वशब्दस्यापि सर्वनाम संज्ञा इष्टा अस्ति। तर्हि कथं व्यवस्था भवेत्? अस्य प्रश्नस्य समाधानाय अत्र उच्यते
यद् बहुव्रीहिः समासः द्विविधः भवति तद्गुणसंविज्ञानः अतद्गुणसंविज्ञानश्च। तद्गुणसंविज्ञान बहुव्रीहिः यत्र भवति तत्र समस्यमान पदानाम अर्थस्याप समस्यमान पदार्थ विशिष्ट अन्य पदार्थस्य प्रतीतिः भवति। अतद्गुण संविज्ञान बहुव्रीहौ तु समस्यमान पदानाम अर्थस्य प्रतीतिः न भवति। यथा लंबकरणम आनय, लंबकरणम अत्र बहुव्रीहि समासः अस्ति न, तर्हि लंबौ करणौ यस्य सः लंबकरणः तं लंबकरणम आनय। लंबकरणम आनय इति उच्यते चेत् लंबकरणविहीनः पुरुषः आनीयते वा, अथवा आनयनक्रियायां करणानामपि अन्वयः भवति तत् विशिष्टस्य पुरुषस्यापि अन्वयः भवति। एवमेव शुक्लवाससम् आनय, शुक्लवाससम् आनय। पीताम्बरः इति उच्यते चेत् भगवान् विष्णुः प्रसिद्धः अस्ति। अधुना यदि अस्यां कक्षायां नैके छात्राः उपविष्टाः सन्ति तर्हि शुक्लवाससम् आनय इति उच्यते चेत् अत्र आगत्य सः आगमिष्यति, कः शुक्लं वस्त्रं धृतवान् अस्ति तं स्वीकृत्य गमिष्यति। तर्हि आनयनक्रियायां शुक्लवर्णानां शुक्लवस्त्राणामपि अन्वयः सञ्जातः न वा। एवं च यत्र समस्यमानपदार्थविशिष्ट अन्यपदार्थस्य तत्र तत्र क्रियायाम् अन्यत्र वा अन्वयः भवति, तत्र तद्गुणसंविज्ञान बहुव्रीहि इति उच्यते। यत्र समस्यमान पदानां यः अर्थः तद्रहितस्यैव अन्यपदार्थस्य क्रियादौ अन्वयः भवति तत्र तद्गुणसंविज्ञान बहुव्रीहि इति उच्यते। दृष्टसागरम् आनय, दृष्टसागरम् आनय। अत्र सागरस्य अन्वयः दृष्टः सागरः येन, तर्हि दृष्टसागरस्य दृष्टः सागरः येन पुरुषेण तस्यैव पुरुषस्य आनयनक्रियायाम् अन्वयः भवति। दृष्टस्य सागरस्य आनयनक्रियायाम् अन्वयः भवति वा? यत् दृष्टसागरम् आनय इति केनचित् उक्तं तदा सः गत्वा दृष्टं सागरमपि आनयति, येन जनेन सागरः दृष्टः तमपि आनयति इति भवति वा? केवलं येन पुरुषेण सागरः दृष्टः तस्यैव पुरुषस्य आनयनं भवति। एवं च दृष्टसागरम् आनय इत्यत्र शुद्धस्य अन्यपदार्थस्यैव क्रियादौ अन्वयः भवति। समस्यमानपदानां यः अर्थः अस्ति तस्य क्रियायाम् अन्वयः नैव भवति। अतः दृष्टसागरः इत्यत्र कः बहुव्रीहिः? अतद्गुणसंविज्ञान बहुव्रीहिः। तत्र तु उदरस्यापि आनयनं भवत्येव, सः उदरं निष्कास्य अस्तु किञ्चित् तिष्ठतु उदरं मम उदरम् उदरशब्दः क्लीवलिङ्गः पुल्लिङ्गो वा? लम्बोदरः तु पुरुषः अस्ति भो, तस्मात् मम उदरं लम्बम् अस्ति अहं तत्र गृहे संस्थाप्य गमिष्यामि इति भवति वा? आनयनक्रियायां लम्बोदरविशिष्टस्यैव पुरुषस्य अन्वयः भवति। सः गच्छति चेत् तेन साकं उदरमपि गच्छति, सागरं तु नागच्छति। सागरः आगच्छति वा? तथैव चित्रगुम् आनय इति उच्यते चेत् सः स्वामी केवलं गच्छति, गावः तत्रैव गोष्ठे एव तिष्ठन्ति। तस्मात् यत्र यस्यां क्रियायाम् अथवा यस्मिन् पदार्थे
अन्य पदार्थस्य अन्वयः अस्ति, अन्य पदार्थस्य अन्वयः तस्मिन् यदि समस्यमान पदानां यः अर्थः तस्यापि अन्वयः भवति चेत् तद्गुण संविज्ञान बहुव्रीहि। यथा लंबकरणम् आनय इत्यत्र आनयन क्रियायाम् अन्य पदार्थः कः अस्ति, पुरुषः, तस्य अन्वयः अस्ति, अपि च करणयोः अपि अन्वयः अस्ति, पुरुषेण साकं करणः अपि आनयन क्रियायाम् अन्वयं प्राप्नोति। किन्तु यत्र क्रियायाम् अथवा कस्मिंश्चित् पदार्थे अन्य पदार्थस्य तु अन्वयः अस्ति, किन्तु समस्यमान पदानां यः अर्थः तस्य अन्वयः न भवति, तत्र अतद्गुण संविज्ञान बहुव्रीहिः इत्युच्यते। यथा दृष्ट सागरम् आनय, अत्र पुरुषः पुरुषस्यैव अन्य पदार्थः अस्ति, पुरुषः, पुरुषस्य तु आनयनक्रियायाम् अन्वयः अस्ति, दृष्टसागरस्य आनयनक्रियायाम् अन्वयः अस्ति वा, नास्ति। तस्मात् अत्र अतद्गुण संविज्ञान बहुव्रीहिः अस्ति। एवं च द्विविधः बहुव्रीहिः अस्ति, सर्वादीनि इत्यत्र अस्माभिः कः बहुव्रीहिः अङ्गीक्रियते, तद्गुण संविज्ञान बहुव्रीहिः स्वीक्रियते। ततश्च अत्र सर्व शब्द घटितः यः समुदायः अस्ति सः अन्य पदार्थः अस्ति, तस्मिन् समुदाये सर्वशब्दोऽपि प्रविष्टः अस्ति, अतः सर्वादीनि पदेन, सर्वादीनि इति पदेन सर्वशब्दघटितस्य समुदायस्य बोधः भवति। ततश्च यथा विश्वादिशब्दानां सर्वनाम संज्ञा भवति, तथैव सर्वशब्दस्यापि सर्वनाम संज्ञा सिद्ध्यति। अतः एवमेव अन्यत्रापि अस्माभिः अङ्गीकर्तव्यं, नराधिभ्यः फक् यत्रापि गणस्य निर्देशः सूत्रे अस्ति, अजाद्यतष्टाप्, तर्हि अजादिशब्देभ्यः टाप् भवति, तर्हि अत्रापि बहुव्रीहिसमासः अस्ति न वा, तर्हि अजशब्दं विहाय अन्येभ्यः टाप् भविष्यति, अजशब्दात् तु टाप् न स्यात्। किन्तु अस्माभिः तत्रापि वक्तव्यम्, अत्र तद्गुणसंविज्ञान बहुव्रीहिः अस्ति, अतः अजशब्दात् अपि भवति, ततः परम् अन्ये ये शब्दाः सन्ति तेभ्यः अपि टाप् प्रत्ययः भवत्येव। तत्र तु अतद्गुणसंविज्ञान बहुव्रीहिः अस्ति, अत एव जक्ष इति सप्तमः, षट् उक्तमस्ति, पुनः जक्ष इति पृथक् उक्तमस्ति, अतः तत्र अतद्गुणसंविज्ञान बहुव्रीहिः अस्ति। एवं किं किम् उज्ज्वलः दृष्टः येन तम् आनय, भवान् दृष्टोज्ज्वलः अस्ति, उज्ज्वलः सः अस्ति, तर्हि केवलं भवन्तमेव नयति, सः तं न नयति, अतः दृष्टोज्ज्वलः इत्यत्र तद्गुणसंविज्ञान बहुव्रीहिः एव अस्ति, तद्गुणसंविज्ञान बहुव्रीहिः अस्ति। दृष्टसागरम् आनय इति वदस्ति भो। एवं च अत्र एवं निष्कर्षः अस्ति, यत्र समवायसम्बन्धेन संयोगसम्बन्धेन वा समस्यमानपदानां यः अर्थः तेन सम्बन्धी अन्यपदार्थः अस्ति, तत्र तद्गुणसंविज्ञान बहुव्रीहिः भवति। यथा लम्बकरणम् आनय, अत्र अन्यपदार्थः कः अस्ति, पुरुषः, समस्यमानपदार्थः कः अस्ति, लम्बकरणौ, तर्हि लम्बकरणयोः पुरुषेण साकं कः सम्बन्धः अस्ति, समवायसम्बन्धः अस्ति, कुतः अवयवावयविनोः समवायः सम्बन्धः भवति। ततश्च समवायसम्बन्धेन अत्र अन्यपदार्थः यः पुरुषः अस्ति सः पुरुषः
समस्यमान पदार्थेन संबद्धः अस्ति तस्मात् लंबकरणम् आनय अत्र कः बहुव्रीहिः तदगुण संविज्ञान बहुव्रीहिः अस्ति एवम् संयोग संबंधेन वा यथा पीतांबरम आनय श्वेतांबरम आनय अत्र अंबरस्य तेन पुरुषेण साकं कः संबंधः अस्ति संयोग संबंधः अस्ति कुतः द्रव्ययोः मध्ये संयोगः एव संबंधः भवति अन्य पदार्थे इति न समस्यमान पदानां यः अर्थः अथवा समस्यमान पदस्य यः अर्थः तस्य अर्थस्य अन्य पदार्थेन साकं यदि संयोगः संबंधः अस्ति अथवा समवायः संबंधः अस्ति तत्र तद्गुण संविज्ञान बहुव्रीहिः भवति यथा लंबोदरम् आनय लंबकरणम् आनय इत्यत्र कः संबंधः अस्ति समस्यमान पदार्थः लंबकरणौ तयोः पुरुषेण साकं कः संबंधः समवायः संबंधः पीतांबरम् आनय इत्यत्र समस्यमान पदार्थस्य पीतांबरस्य पुरुषेण साकं कः संबंधः संयोग संबंधः अतः यत्र समस्यमान पदार्थः अथ च अन्य पदार्थः इत्यनयोः मध्ये संयोगः संबंधः अस्ति तदा तद्गुण संविज्ञान बहुव्रीहिः समवायः संबंधः अस्ति चेत् तदानीमपि समवायः अथ च संयोगः नास्ति अपि तु कश्चित् अन्यः संबंधः अस्ति तदा अतद्गुण संविज्ञान बहुव्रीहिः यथा दृष्टसागरम् आनय दृष्टसागरेण साकं पुरुषस्य कः संबंधः अस्ति इत्युक्ते कर्तृत्वसंबंधः अस्ति पुरुषस्य तु दर्शनक्रियया साकं कर्तृत्वसंबंधः अस्ति संयोगः संबंधः नास्ति समवायः संबंधः नास्ति एवमेव चित्रगुम् आनय अत्र गवासाकं कः संबंधः अस्ति स्वस्वामीभावः संबंधः अस्ति संयोगः संबंधः समवायः वा संबंधः नास्ति अत्र कः संबंधः तर्हि अत्र समवायः संबंधः अस्ति कुतः आदिशब्दः अवयववाची अस्ति अतः सर्वादिपदार्थस्य सर्वादिघटितसमुदायेन साकं कः संबंधः अस्ति समवायः संबंधः अस्ति अतः अन्यपदार्थः कः अस्ति सर्वपदघटितसमुदायः तेन साकं सर्वपदार्थस्य कः संबंधः यथा हस्तस्य अनेन शरीरेण साकं कः संबंधः तथैव सर्वपदार्थस्य सर्वपदार्थः इत्युक्ते अत्र सर्वशब्दः सर्वशब्दस्य सर्वपदघटितसमुदायेन साकं कः संबंधः समवायः संबंधः अतः अत्र तद्गुण संविज्ञान बहुव्रीहिः अस्ति तस्मात् अत्र सर्वशब्दरहितः यः सर्वादिसमुदायः अस्ति विश्व इति सः अन्यपदार्थः नास्ति अपि तु सर्वशब्दघटितः समुदायः अन्यपदार्थः अस्ति तस्मात् सर्वादीनि सर्वनामानि इत्यस्य अर्थः भवति सर्वशब्दघटितसमुदायघटकानां सर्वशब्दघटितसमुदायघटकानां सर्वनाम संज्ञा भवति सर्वशब्दघटितसमुदायः सर्वविश्व उभय इति समुदायः तद्घटकः यथा विश्वशब्दः अस्ति तथैव सर्वशब्दः अपि अस्ति अतः सर्वशब्दस्यापि सर्वनाम संज्ञा भवति पुनः विश्वादीनां तु सर्वनाम संज्ञायां कोऽपि क्लेशः नास्ति अन्येषां स्यात् सर्वशब्दस्य न स्यात् किन्तु सर्वशब्दस्यापि सर्वनाम संज्ञा इष्टा अस्ति न वा तर्हि अत्र किं प्रमाणं यदि कश्चित् पृच्छति सर्वशब्दस्य सर्वनाम संज्ञा अस्ति
अथवा अत्र तद्गुण संविज्ञान बहुब्रीहि अस्ति इत्यत्र किं प्रमाणं तर्हि हलि सर्वेषां इति निर्देशः अत्र प्रमाणम् अस्ति। यदि सर्वशब्दस्य सर्वनाम संज्ञा न स्यात् तदा सर्वेषां इति प्रयोगः न स्यात्। षुडागमः आमि सर्वनाम्नः षुट् षुड् इति न स्यात्। यथा यथासङ्ख्यमनुदेशः समानाम् इति अस्ति। यथासङ्ख्य तर्हि सर्वादिगणे अपि समशब्दः पठितः अस्ति न वा, अतः समेषाम् इति प्रयोगः अपि भवति, समानाम् इति प्रयोगः अपि भवति। तर्हि समानाम् इति प्रयोगः कथम्? तस्मात् द्वौ समशब्दौ स्तः, एकः तुल्यपर्यायः एकः सर्वपर्यायः। सर्वादिगणे यः समशब्दः पठितः अस्ति सः सर्वपर्यायः अस्ति, तुल्यपर्यायः नास्ति। अतः सर्वपर्यायस्य समशब्दस्यैव सर्वनाम संज्ञा भवति, तुल्यपर्यायस्य समशब्दस्य सर्वनाम संज्ञा न भवति। अत एव यथासङ्ख्यमनुदेशः समानाम् इत्यस्मिन् सूत्रे आचार्येण समानाम् इति प्रयोगः कृतः, समेषाम् इति प्रयोगः न कृतः। कुत्र इत्युक्ते कुत्र? तत्र तु अतद्गुण संविज्ञान बहुब्री। किमर्थं तद्गुणत्वं? इत्युक्ते तत्र प्रकारान्तरेण उक्तं स्यात्, काशिकायां किम् उक्तम् अहं न स्मरामि, किन्तु यदि भवान् परिभाषां पठति बहुब्रीहौ तद्गुणसंविज्ञानमपि, तत्र तद्गुणसंविज्ञानस्य उदाहरणं दत्तं, सर्वादीनि सर्वनामानि, पुनः जक्षित्यादयः षट् इदं, यतो हि तदानीं तु सप्त भवन्ति, जक्षिश्च सप्तमः, तर्हि षट् इति कथनेन तत्र कथं समासः अस्ति? जक्ष इत्यादयः इति पदेन जक्षित्यस्य ग्रहणं क्रियते चेत् तद्गुणत्वं तत्र सम्भावितमस्ति, अन्यथा अतद्गुणत्वम्। तर्हि विषयः ज्ञातः, तद्गुणसंविज्ञान बहुब्रीहि यत्र भवति तत्र समस्यमानपदानां यः अर्थः तस्यापि अन्यस्मिन् अर्थे सम्बन्धः भवति। अतः अत्र सर्वनाम संज्ञा यदा भवति तदा यथा विश्वादिशब्दानां सर्वनाम संज्ञा भवति तथैव सर्वशब्दस्यापि सर्वनाम संज्ञा भवति। अर्थः वक्तव्यः अस्ति चेत् तथैव वक्तव्यं। सर्वशब्दघटितसमुदायघटकानां सर्वनाम संज्ञा भवति। सर्वशब्दघटितः यः समुदायः भविष्यति तद्घटकः सर्वशब्दोऽपि भविष्यति न वा, अतः तस्यापि सर्वनाम संज्ञा भवति। अत्र पुनः तदन्तस्यापि सर्वनाम संज्ञा स्वीक्रियते। सर्व इत्यादि केवलानां तु सर्वनाम संज्ञा भवत्येव, परम सर्व इत्यस्यापि सर्वनाम संज्ञा भवति, किन्तु तदन्तविधिं विना कथं स्यात्? तर्हि भाष्यकारेण अस्मिन् सूत्रे तदन्तविधिः स्वीकृतः अस्ति। तदन्तविधिः केन सूत्रेण भवति? केन विधिस्तदन्तस्य इति सूत्रेण भवति। ततश्च अत्र शब्दस्वरूपाणि इति विशेष्यस्य अध्याहारः क्रियते। कस्य अध्याहारः? तत्र सर्वादीनि इति विशेषणमस्ति, ततश्च सर्वादिगणपठितशब्दान्तानि यानि शब्दस्वरूपाणि, सर्वादिगणपठितशब्दान्तानि यानि शब्दस्वरूपाणि तानि सर्वनामसंज्ञानि स्युः इति अर्थः भवति। ततश्च सर्वशब्दः अपि व्यपदेशिवद्भावेन तदन्तः अस्ति, अतः तस्यापि सर्वनाम संज्ञा भवति। पुनः परम सर्व इति यः शब्दः अस्ति तस्यापि सर्वनाम संज्ञा भवति, तस्य प्रयोजनम् अग्रे वदिष्यति।
राम शब्दः व्यपदेशीवद् भावेन राम शब्दान्तः भविष्यति नव। यदि तदंतस्य सर्वनाम संज्ञा अस्ति चेत् केवलस्य कथम्, केवलस्य अस्ति चेत् तदंतस्य कथम्, तदंत विधिम संपाद्य परम सर्व इत्यस्य सर्वनाम संज्ञा भवति। किम्? हाँ, अतएव असहाय यत्र केवलः सर्व शब्दः अस्ति, एकः शब्दः अस्ति परम सर्व, एकः शब्दः अस्ति सर्व, तर्हि परम सर्व इति शब्दः तु सर्वादि गण पठित शब्दान्तः अस्ति न वा, अतः परम सर्व इत्यस्य सर्वनाम संज्ञायां कोऽपि क्लेशः नास्ति। सर्व शब्दस्तु सर्वान्तः नास्ति, तस्य कथं सर्वनाम संज्ञा, तर्हि व्यपदेशीवद् भावेन सोऽपि सर्वान्तः अस्ति। एवमेव सर्वत्र यत्र यत्र तदंत विधिः भवति तत्र केवले कार्यं कर्तव्यमस्ति चेत् व्यपदेशीवद् भावेनैव कर्तव्यम्। अवगतम्? तस्य फलं मूले अहं वदिष्यामि। अतः अत्र तदन्तसंज्ञापक्षः अस्ति। अत्र अपरं पदमस्ति सर्वनामानि इति। सर्वनामानि इत्यत्र सर्वनाम इति संज्ञावाचकं पदमस्ति न, तर्हि एकं सूत्रं पठितं स्यात् पूर्वपदात् संज्ञायाम् अगः इत्यनेन णत्वं भवति, तर्हि अत्रापि णत्वं स्यात्, यतोहि सर्व इति पूर्वपदे णत्वस्य निमित्तं विद्यते। तर्हि पूर्वपदात् संज्ञायाम् अगः इत्यनेन णत्वं प्राप्तमस्ति, तत् कुतः न कृतम्? यदि वयं वदामः छान्दसं सौत्रत्वात् णत्वाभावः इति यदि उच्यते चेत् वृत्तौ अपि भट्टोजी दीक्षितेन किम् उक्तं? सर्वनाम संज्ञानि स्युः। तर्हि सूत्रे णत्वाभावः सौत्रत्वात् वक्तुं शक्यते, वृत्तौ तु वक्तुं न शक्यते। अथवा लोके यदि वयं सर्वनाम शब्दस्य प्रयोगं कुर्मः तर्हि णत्वरहितम् असाधुः स्यात्। अतः अस्य समाधानं दत्तं, बाधकानि एव निपातनानि भवन्ति। अत्र निपातनात् णत्वाभावः न तु सौत्रत्वात् णत्वाभावः। निपातनं च बाधकं भवति, निपातनं च, तस्मात् सूत्रेण णत्वं प्राप्तम् आसीत्, तस्य निपातनात् बाधः सञ्जातः, ततश्च सर्वनाम शब्दे कुत्रापि णत्वं न भविष्यति, लोके अपि न भविष्यति, सूत्रे अपि न भविष्यति। एवं निपातनम् इत्युक्ते निर्देशः एव निपाते प्रमाणमस्ति, अनेनैव निर्देशेन निपातनं क्रियते यत् सर्वनाम शब्दे णत्वं न भवति। अवगतम्? अधुना किञ्चित् मूलं पठामः। सर्वादीनि सर्वनामानि, सर्वादीनि शब्दस्वरूपाणि सर्वनाम संज्ञानि स्युः। तदन्तस्यापि इयं संज्ञा द्वन्द्वे च इति ज्ञापकात्। द्वन्द्वे च इति सूत्रं सर्वनाम संज्ञायाः निषेधकम् अस्ति। तत्र द्वन्द्वे इत्यत्र प्रथमार्थे सप्तमी अस्ति। कस्मिन् अर्थे सप्तमी अस्ति? तस्मात् द्वन्द्वे इत्यस्य अर्थः अस्ति द्वन्द्वः। द्वन्द्वः सर्वनाम संज्ञः न भवति। द्वन्द्वः सर्वनाम संज्ञः न भवति। उदाहरणं किमस्ति? वर्णाश्रमेतराः। षष्ठी विभक्तौ किं रूपं भवति? वर्णाश्रमेतराणां। प्रथमायां विभाषा जसि इत्यनेन विकल्पः भवति, तस्मात् वर्णाश्रमेतरे वर्णाश्रमेतराः उभयथापि रूपं भवति। षष्ठी विभक्तौ किं रूपं? वर्णाश्रमेतराणां। अत्र यदि द्वन्द्वे च इति सूत्रस्य, द्वन्द्वे इत्यत्र सप्तम्यर्थे एव सप्तमी अस्ति इति यदि स्वीकुर्मः, तदा कः अर्थः? द्वन्द्वे विद्यमानानि सर्वादीनि सर्वनाम संज्ञानि न स्युः। द्वन्द्वे विद्यमानानि सर्वादीनि सर्वनाम संज्ञानि न स्युः।
तदंत पक्षः यदा अंगीक्रियते तदा इत्युक्ते प्रथमार्थे यदा सप्तमी अंगीक्रियते तदा कः अर्थः द्वंद्वः सर्वनाम संज्ञः न भवति अयमेव अर्थः इष्टः अस्ति तर्हि वर्णाश्रमेतर इति द्वंद्वः अस्ति सर्वादि गणे वर्णाश्रमेतर इति शब्दस्य पाठः अस्ति वा तत्र तु इतर इत्यस्यैव पाठः अस्ति यदि तदंत संज्ञा न स्यात् तदंत संज्ञा न स्यात् तर्हि वर्णाश्रमेतर इति शब्दस्य सर्वनाम संज्ञा प्राप्ता एव नास्ति तस्य वर्णाश्रमेतर शब्दस्य सर्वनाम संज्ञा निषेधाय यत् द्वंद्वे च इति सूत्रम् आरब्धं द्वंद्वः सर्वनाम संज्ञा न भवति इत्यर्थकं तस्य कापि आवश्यकता अस्ति वा नास्ति अतः द्वंद्वे च इति सूत्रम् तदानीमेव सफलं भवति यदा तदंतस्य सर्वनाम संज्ञा स्वीक्रियते तदंतस्य स्वीक्रियते चेत् वर्णाश्रमेतर इति द्वंद्वः सर्वादि गण पठित शब्दांतः अस्ति न वा सर्वादिगणे इतर शब्दः अस्ति तदन्तः वर्णाश्रमेतर इति शब्दः अस्ति तस्य सर्वनाम संज्ञा प्राप्ता तस्य निषेधाय द्वंद्वे च इति सूत्रम् आरब्धम् अस्ति अतः द्वंद्वे च इति सूत्रमेव अत्र प्रमाणम् अस्ति यत् तदन्तस्य अपि सर्वनाम संज्ञा भवति फलम् किम् तदंतस्य सर्वनाम संज्ञायाः फलम् किम् तर्हि तेन परम सर्वत्र इति त्रल परम भवकान इत्यत्र अकच्च सिद्ध्यति परम सर्वत्र परम इत्यत्र त्रल सिद्ध्यति त्रल प्रत्यय विधायकम् सूत्रम् सप्तम्यास् त्रल तस्य अर्थः अस्ति सर्वनाम शब्द प्रकृतिकात् सप्तम्यन्तात् त्रल भवति यदि केवलस्य सर्वनाम संज्ञां स्वीकुर्मः यदि तदन्तस्य सर्वनाम संज्ञां तर्हि परम सर्व इत्यत्र सर्वनाम संज्ञा कः कः शब्दः अस्ति सर्व शब्दः अस्ति परम सर्व इति शब्दः सर्वनाम संज्ञा तर्हि परम सर्वस्मिन् इत्यत्र सप्तमी विभक्तेः प्रकृतिभूतः शब्दः कः अस्ति सः सर्वनाम संज्ञा अस्ति वा नास्ति सूत्रस्य अर्थः कः अस्ति सर्वनाम प्रकृतिकात् सप्तम्यन्तात् त्रल भवति तर्हि सर्वनाम प्रकृतिकं सप्तम्यन्तं परम सर्वस्मिन् अस्ति वा नास्ति अतः तदन्तस्य संज्ञा स्वीक्रियते तदा एव परम सर्वत्र परम सर्वतः इत्यादि प्रयोगाणां सिद्धिः भवति अतः अस्माभिः अवश्यं तदन्तस्य संज्ञा स्वीकर्तव्या सप्तमी अस्ति द्वंद्वे इत्यस्य अर्थः द्वंद्वः तदा कः अर्थः स्यात् तदा द्वंद्वे विद्यमानानि यानि द्वंद्वे विद्यमानानि यानि शब्दस्वरूपाणि तानि सर्वनाम संज्ञानि न स्युः तदा वर्णाश्रमेतर इत्यत्र अयं द्वंद्वः अस्ति तत्र विद्यमानं सर्वादि शब्दस्वरूपं किमस्ति इतर तस्य सर्वनाम संज्ञायाः निषेधः स्यात् वर्णाश्रमेतर इत्यस्य या सर्वनाम संज्ञा तस्य निषेधः न स्यात् किन्तु तदंत पक्षः भाष्यकारेण स्वीकृतः अस्ति अतः तदंतस्यापि संज्ञा भवति ततश्च द्वंद्वे इत्यत्र प्रथमार्थे सप्तमी स्वीकर्तव्या न विग्रहवाक्येन विग्रहवाक्ये तु सर्वनाम संज्ञा भवत्येव वर्णाश्रमेतर इति द्वंद्वः अस्ति न वा अधुना अयं द्वंद्वः सर्वादि गण पठित शब्दांतः अस्ति न वा
तर्हि तदंत संज्ञा यदा स्वीक्रियते तदा वर्णाश्रमे तर इत्यस्य सर्वनाम संज्ञा प्राप्ता, इतर इत्यस्य तु सर्वनाम संज्ञा अस्त्येव। अधुना समुदायस्य सर्वनाम संज्ञायाः निषेधः भवति, तत्र विद्यमानस्य इतर शब्दस्य सर्वनाम संज्ञायाः निषेधः न भवति। यदि तदंत संज्ञां न स्वीकुर्मः तर्हि परम सर्वत्र इत्यत्र त्रल् न स्यात्। अतः अवश्यं तदंतस्य सर्वनाम संज्ञा स्वीकर्तव्या। ततश्च वर्णाश्रमेतर शब्दस्य प्राप्ताया सर्वनाम संज्ञा तन्निषेधाय द्वंद्वे च इत्यस्मिन् सूत्रे प्रथमार्थे सप्तमी अवश्यं स्वीकर्तव्या। तेन वर्णाश्रमेतर शब्दस्य सर्वनाम संज्ञा न भवति। तेन वर्णाश्रमेतराणाम् इति यदा प्रयोगः भवति तदा आमि सर्वनाम्नः सुट् इत्यस्य कः अर्थः कृतः? अवर्णान्तात् अङ्गात् परस्य सर्वनाम्नः विहितस्य आमः सुट् स्यात्। तर्हि वर्णाश्रमेतर आम्, अत्र सर्वनाम संज्ञकात् शब्दात् परः तु आमस्ति। वर्णाश्रमेतर इत्यत्र इतर शब्दः सर्वनाम संज्ञकः अस्ति, तस्मात् परः तु अस्ति, किन्तु सर्वनाम संज्ञकात् शब्दात् आम विहितः अस्ति वा? आम कस्मात् विहितः अस्ति? वर्णाश्रमेतर, वर्णाश्रमेतर इत्यस्मादेव आम विहितः अस्ति न वा? तस्य सर्वनाम संज्ञायाः निषेधः संजातः, अतः तत्र सुट् न भवति। अवयवस्य द्वन्द्वे यानि द्वन्द्वस्य मध्ये ये सर्वनाम संज्ञकाः शब्दाः सन्ति तेषां सर्वनाम संज्ञा भवतु नाम तेन प्रयोगेषु कोऽपि क्लेशः न भवति, तदन्तस्य निषेधः कृतः। अवगतम्? तेन परम सर्वत्र इति त्रल् परम भवकान् इत्यत्र अकच्च सिद्ध्यति। किम किम वर्णाश्रमेतर आम इति स्थिति अस्ति, भवान् किं स्वीकर्तुम् इच्छति? सप्तम्यर्थे एव सप्तमी भवतु। तदा कः अर्थः? कुत्र तदन्त विधिं कृत्वा इत्युक्ते कस्मिन् सूत्रे तदन्त विधिम् इच्छति भवान्? सर्वादीनि सर्वनामानि इति सूत्रे। तर्हि सर्वादीनि सर्वनामानि इति सूत्रेण वर्णाश्रमेतर शब्दस्य सर्वनाम संज्ञा विद्यते न वा? इतर शब्दस्य तु पूर्वतः एव सर्वनाम संज्ञा अस्ति, अतः अत्र वर्णाश्रमेतर इत्यस्यापि सर्वनाम संज्ञा अस्ति, इतर इत्यस्यापि सर्वनाम संज्ञा अस्ति। अधुना कः क्लेशः? सत्यम्। तर्हि इतर शब्दस्य सर्वनाम संज्ञायाः निषेधः भविष्यति, वर्णाश्रमेतर शब्दस्य सर्वनाम संज्ञायाः निषेधः न भविष्यति। अयं द्वन्द्वः अस्ति, इदं द्वन्द्वे नास्ति। वर्णाश्रमेतर इति द्वन्द्वः अस्ति, तत्र विद्यं सर्वनाम किम् अस्ति, तस्य निषेधः भवेत्। समुदायस्य सर्वनाम संज्ञायाः निषेधस्तु न स्यात्। अवगतम्? निषेध सूत्रे तदंत विधि नास्ति भो, निषेध विधायके सूत्रे तु तदंत विधि नास्ति। तत्र अतः तदंतस्य संपूर्ण द्वंद्वस्य सर्वनाम संज्ञायाः निषेधः कर्तव्यः अस्ति चेत् द्वंद्वे इत्यत्र प्रथमार्थे सप्तमी वक्तव्या। अतः तथा बहुत्र अङ्गीक्रियते अस्माभिः। द्वंद्वे विहितानां न, द्वंद्वे विद्यमानानां सर्वादि शब्दानां सर्वनाम संज्ञा न स्यात्। समुदायस्य
अधुना यदि तदंत विधि न स्वीक्रियते चेत समुदायस्य प्राप्ता एव नास्ति, किंतु तदा परम सर्वस्मै इति प्रयोगः न स्यात्, परम सर्वेषाम् इत्यादीनां सिद्धि न स्यात्, अतः तदंत संज्ञा स्वीकर्तव्य। तदंत संज्ञा स्वीक्रियते चेत वर्णाश्रमेतर इत्यस्य सर्वनाम संज्ञा प्राप्ता अस्ति। अधुना यदि द्वंद्वे भवान सप्तम्यर्थे सप्तमीं वदति चेत इतर शब्दस्य सर्वनाम संज्ञायाः निषेधस्तु भविष्यति, वर्णाश्रमेतर शब्दस्य सर्वनाम संज्ञायाः निषेधः, ततश्च वर्णाश्रमेतराणाम् इति प्रयोगः न स्यात्, षडागमापत्तिः अस्ति। तर्हि कस्य आवश्यकता नास्ति? द्वन्द्वे च इत्यस्य आवश्यकता नास्ति, तद् अनर्थकं स्यात्। अत एव व्यर्थीभूय किमपि ज्ञापयति भोः, किमपि सूत्रं व्यर्थं सदैव ज्ञापयति न वा, अतः इति ज्ञापयति, अन्यथा द्वन्द्वे च इत्यस्य कापि आवश्यकता नास्ति। अवयवस्य सर्वनाम संज्ञायाः निषेधे किमपि फलं नास्ति। अवगतम्? तर्हि एवम् अत्र सर्वादीनि सर्वनामानि इत्यस्मिन् सूत्रे त्रयः विचाराः सन्ति। सर्वादीनि इत्यत्र कः बहुव्रीहिः? तद्गुणसंविज्ञान बहुव्रीहिः। सर्वनामानि इत्यत्र अणत्वं कुतः न? तर्हि निपातनात् अणत्वाभावः। अनेन सूत्रेण केवलस्य संज्ञा क्रियते तदन्तस्य वा? तर्हि तदन्तस्य संज्ञा क्रियते, केवलस्य संज्ञा न क्रियते। केवलस्यापि व्यपदेशिवद्भावेन भवति, वस्तुतः अत्र तदन्तविधिः अस्ति। प्रयोग सूत्रं किमस्ति? द्वन्द्वे च। तर्हि यदि सप्तमी कस्मिन् अर्थे भवति? अधिकरणे अर्थे भवति। यदि अधिकरणे अर्थे सप्तमी स्यात् तर्हि कः अर्थः स्यात्? द्वन्द्वे विद्यमानं यत् सर्वादि शब्दस्वरूपं तत् सर्वनाम संज्ञं न स्यात्। यतो हि सप्तमी अस्ति चेत् विद्यमानं इत्यस्य अध्याहारः कर्तव्यः, अधिकरणे आधेयः विद्यमानः भवति। तेन वर्णाश्रमेतर इति द्वन्द्वः अस्ति, तत्र विद्यमानं सर्वादि शब्दस्वरूपं किमस्ति? इतर। तस्य सर्वनाम संज्ञा निषिद्धा स्यात्, तदंत विधि न जाता। किंतु अस्माभिः सर्वनाम संज्ञायां तदंत पक्ष अपेक्षितः अस्ति, तर्हि वर्णाश्रमेतर इत्यस्यापि सर्वनाम संज्ञा प्राप्ता, तन्निषेधाय सप्तम्यर्थे सप्तमी स्वीकर्तुं न शक्यते। अतः द्वन्द्वे इत्यस्य अर्थः अस्ति द्वन्द्वः, तर्हि द्वन्द्वे इत्यस्य द्वन्द्वः इति अर्थः कर्तव्यश्चेत् किं वक्तव्यं? द्वन्द्वे इत्यत्र या सप्तमी अस्ति सा अधिकरणे अर्थे नास्ति, अपि तु प्रातिपदिकार्थे अस्ति, अर्थात् प्रथमार्थे सप्तमी अस्ति। यथा कारके इति सूत्रमस्ति न वा, किन्तु वृत्तौ किं लिखितं? कारकं। सर्वत्र कारकं कारकम् इत्येव लिखितमस्ति न वा, तर्हि कारके इत्यस्य अर्थः कारकम् इति कथं? तर्हि प्रथमार्थे सप्तमी अस्ति। इदं सूत्रेषु सम्भवति। सुपांशुलुक् इति सूत्रं पठितं न वा, तत्र विभक्तीनां व्यत्यासोऽपि भवति, प्रथमार्थे सप्तमी सप्तम्यर्थे प्रथमा एवं व्यत्यासः सूत्रेषु भवितुम् अर्हति। इत्युक्ते वेदे भवति, सूत्रम् अस्माकं तथैव अस्ति, अतः सूत्रेषु अपि भिन्न विभक्ति नाम अर्थे भिन्ना भिन्ना विभक्ति भवितुम् अर्हति। अधुना द्वंद्व संज्ञा कस्य अस्ति? वर्णाश्रमेतर, अतः द्वंद्वः सर्वनाम संज्ञः न भवति। द्वंद्व संज्ञा प्रत्येकं नास्ति, द्वंद्व संज्ञा कस्य अस्ति? वर्णाश्रमेतर इत्यस्य अस्ति, अतः तस्य सर्वनाम संज्ञायाः निषेधः संजातः। अवगतम्? तस्य फलं किम् अस्ति? तदन्त संज्ञा पक्ष स्वीकारस्य फलं किम्? तर्हि परम सर्वस्मै, पुनः परम सर्वत्र,
परम भवकान इत्यादि प्रयोगाणाम सिद्धि। एवं चिंतयन्तु, कश्चित् यदि वदेत् तदन्तस्य संज्ञां न स्वीकुर्मः, तदन्तस्य संज्ञां यतो हि संज्ञा विधायकेषु सूत्रेषु तदन्त विधिः न भवति, कुतः अतः इदमपि संज्ञा विधायकं सूत्रमस्ति न वा, येन विधिस्तदन्तस्य इति सूत्रेण किं तदन्त विधिः भवति, तदन्त विधिः भवति न वा। किन्तु तत्रैव इदं वचनमस्ति समास प्रत्यय प्रत्ययग्रहणे यस्मात् सा विहितस्त, अस्याः तु अत्र अवसरः नास्ति, अस्य अवसरः नास्ति, अतः तदन्तसंज्ञा भवितुम् अर्हति। तदन्तस्य सर्वनाम संज्ञायां कोऽपि क्लेशः नास्ति, किन्तु वयं तदन्तविधिं न स्वीकुर्मः। तर्हि परं सर्वस्मै इति प्रयोगस्य सिद्धिः कथं स्यात्? परं तस्य उपायः कः? तर्हि सर्वनाम्नः स्म इति सूत्रमस्ति। किं सूत्रमस्ति? तस्य सूत्रस्य तथा अर्थः अस्माभिः वक्तव्यः, येन सर्वस्मै इत्यस्यापि सिद्धिः स्यात्, परं सर्वस्मै इत्यस्यापि सिद्धिः स्यात्। तर्हि कम् अर्थं भवान् वदिष्यति? अदन्तात् सर्वनाम्नः परस्य, अदन्तात् गेह इत्यस्य स्थाने इस्मै स्यात्। तर्हि परम सर्व, परम अत्र सर्व इति अदन्तं सर्वनाम अस्ति न वा? परम सर्व इत्यस्य सर्वनाम संज्ञा नास्ति, किन्तु सर्व इत्यस्य सर्वनाम संज्ञा अस्ति न वा? तस्मात् परः गेह प्रत्ययः अस्ति, तस्य स्थाने इस्मै भविष्यति। तर्हि अति सर्वस्मै इत्यत्रापि स्यात्, अति सर्व ङे, अत्रापि अदन्तात् सर्वनाम्नः परः ङे अस्ति न वा? तर्हि अति सर्वस्मै इति प्रयोगस्य आपत्ति, अतः अति सर्वस्मै इति प्रयोगः न भवेत्, परं सर्वस्मै इति प्रयोगश्च भवेत्। तदर्थम् अस्माभिः तथा भूतः अर्थः सर्वनाम्नः स्मै इति सूत्रस्य कल्पनीयः। तर्हि कः अर्थः क्रियते? सर्वनाम्नः इत्यत्र विहित विशेषणम् अस्ति, अतः इति पञ्चम्यन्तं पदम् अनुवर्तते, अङ्गात् इति आगच्छति, अतः इदम् अङ्गात् इत्यस्य विशेषणम् अस्ति, तेन अदन्तात् अङ्गात् परस्य सर्वनाम्नः विहितस्य ङेः इत्यस्य स्थाने इस्मै स्यात्। अधुना परम सर्व इति अस्ति, परम सर्व ङे, अति सर्व ङे, सर्व ङे, सर्व इदम् अदन्तम् अङ्गम् अस्ति, तस्मात् परः ङे प्रत्ययः अस्ति न वा? पुनः उभयम् उक्तम्, अदन्तात् अङ्गात् परस्य, अदन्तात् अङ्गात् सर्वनाम्नः विहितस्य ङेः इत्यस्य स्थाने इस्मै स्यात्। ङे प्रत्ययः कीदृशः भवेत्? अदन्तात् अङ्गात् परः भवेत्, सर्वनाम्नः विहितः भवेत्। तर्हि सर्व ङे, अत्र सर्व इति अदन्तमङ्गमस्ति न वा? तस्मात् परः ङे प्रत्ययः अस्ति, पुनः सर्व इति सर्वनाम अपि अस्ति न वा? तस्मात् विहितः अपि अयं ङे प्रत्ययः अस्ति न वा? अतः तत्र गच्छामः क्रमेण, अतः सर्वस्मै इति सिद्धम्। अधुना तदन्तस्य संज्ञा तु न स्वीकृता, ततश्च अतिसर्व ङे, अतिसर्व, अत्र अदन्तात् अङ्गात् परः ङे प्रत्ययः अस्ति, किन्तु सर्वनाम्नः विहितः अस्ति वा? अतिसर्व इत्यस्य केनापि सर्वनाम संज्ञा विहितः वा? यतो हि तदन्तसंज्ञा पक्षः नास्ति, अतः अतिसर्व ङे इत्यत्र स्मै आदेशः न भविष्यति, ततश्च ङेरयः इत्यनेन आदेशः भविष्यति, तेन अतिसर्वाय इति प्रयोगः सिद्ध्यति, किन्तु परं सर्वस्मै इत्यपि न स्यात्। परं सर्व ङे, अत्र परं सर्व इदम् अदन्तमङ्गमस्ति, तस्मात् परः ङे प्रत्ययः अस्ति न वा?
अतः अदंता तंगात परः तु अस्ति किंतु सर्वनामनः विहितः नास्ति। अतः जसः सि सर्वनामनः स्मै गसिंग्योः स्मात् स्मिनौ आमि सर्वनामनः सुट इति चतुर्णां सूत्राणां यः अर्थः अस्माकम् अपि इष्टः अस्ति तस्मिन् पक्षे इष्टस्य सिद्धये अनिष्टस्य परिहाराय तदंत संज्ञापक्षः अस्माभिः अवश्यम् अंगीकर्तव्यः। जसः सि इत्यस्य अर्थः वक्तव्यः अदन्तात् अंगात् परस्य सर्वनामनः विहितस्य जसः सि स्यात्। सर्वनामना इस्म इत्यस्य कः अर्थः वक्तव्यः अदन्तात् अंगात् परस्य सर्वनामनः विहितस्य इस्मै स्यात्। गसिंग्योः स्मात् स्मिनौ इत्यस्य कः अर्थः वक्तव्यः अदन्तात् अंगात् परयोः सर्वनामनः विहितयोः गसिंग्योः स्थाने स्मात् स्मिनौ भवतः। आमि सर्वनामनः सुट इत्यस्य कः अर्थः वक्तव्यः अदन्तात् अंगात् परस्य सर्वनामनः विहितस्य अयम् अर्थः अवश्यं वक्तव्यः अस्ति। ततश्च परम सर्वस्मै परम सर्वेषां परम सर्वस्मिन् इत्यादि प्रयोग परम सर्वस्मात् इत्यादि प्रयोगाणां सिद्धये अस्माभिः तदन्तस्य संज्ञा अवश्यं स्वीकर्तव्या। अवगतम् अवगतम्। भवान् कं पक्षम् इच्छति तदन्त संज्ञापक्षम् इच्छति अथवा केवल संज्ञापक्षम् इच्छति न क्रमेण विचारयामश्चेत् समाधानं भविष्यति। त्रयः प्रयोगाः सन्ति सर्वस्मै परम सर्वस्मै अतिसर्वाय एतेषां त्रयाणां प्रयोगाणां साधनं कर्तव्यमस्ति। अधुना भवान् केवल संज्ञापक्षं स्वीकरोति सर्वादिगणे यः शब्दः पठितः तस्यैव सर्वनाम संज्ञा भवति तदन्तस्य सर्वनाम संज्ञा न भवति। अधुना भवान् सर्वनाम्नः स्मै इति सूत्रस्य तथार्थं प्रतिपादयतु येन सर्वस्मै इति सिद्धं स्यात् परं सर्वस्मै इति सिद्धं स्यात् किन्तु अतिसर्वस्मै इति न भवेत्। तादृशः अर्थः अधुना वक्तव्यः अस्ति। यदि वयं वदामः सर्वनाम्नः इत्यत्र पञ्चमी विभक्ति अस्ति का विभक्ति अस्ति पञ्चमी विभक्ति अस्ति तर्हि कः अर्थः भविष्यति सर्वनाम अदन्तात् सर्वनाम्नः परस्य ङे इत्य विहित मास्तु अदन्तात् सर्वनाम्नः परस्य ङे इत्यस्य तर्हि परम सर्व ङे अत्र अदन्तं सर्वनाम किमस्ति सर्व तस्मात् परः स्मै अस्ति न वा ङे अस्ति न वा तस्य स्थाने स्मै भविष्यति सर्व इत्यत्रापि भविष्यति किन्तु अतिसर्व ङे अत्रापि भविष्यति न वा केवल पक्षे एव उच्यते। यदि भवान् तदन्तस्य भवान् तदन्त संज्ञापक्षो वा भवेत् केवल संज्ञापक्षो वा भवेत् सर्वस्मै इति प्रयोगः इष्टः परम सर्वस्मै इति प्रयोगः किन्तु अतिसर्वस्मै इति प्रयोगः नेष्टः। अधुना भवान् यदि केवल संज्ञापक्षं स्वीकरोति चेत् सर्वनाम्नः स्मै इति सूत्रस्य तथा अर्थः अस्माभिः वक्तव्यः येन सर्वस्मै परम सर्वस्मै इत्यत्र तु स्मै स्यात् किन्तु अतिसर्वस्मै इत्यत्र न स्यात् कमर्थं वदिष्यति कोऽपि मार्गः नास्ति। अतः सर्वनाम्नः स्मै इत्यस्य सिद्धान्तभूतः अर्थः कः अस्ति अदन्तात् अङ्गात् परस्य सर्वनाम्नः
विहितस्य ने इत्यस्य स्थाने स्मै स्यात् इत्येव अर्थः अस्माभिः वक्तव्यः। किं वदिष्यति? अदन्तात् सर्वनाम्नो विहितस्य इत्येव वदिष्यति चेत् अति सर्व परम सर्व इदम अदंतम सर्वनाम अस्ति वा? तदंत संज्ञा न स्वीकृता भवद् भी। तत् पक्षद्वयमपि पृथक् पृथक् मनसि स्थापयन्तु। यदि वयं तदंत संज्ञां न स्वीकुर्मः तदा क्लेशः भविष्यति न? परम सर्वस्मै इति न स्यात्। यदि अदन्तात् सर्वनाम्नः परस्य इति वदामः तर्हि अतिसर्वस्मै इत्यपि स्यात्, किन्तु अतिसर्वस्मै इति प्रयोगः परम सर्वस्मै इति प्रयोगश्च इष्टः। अतः अस्माभिः तदन्तस्य सर्वनाम संज्ञा स्वीकर्तव्या। तदन्तस्य पर केवल पक्षे परम सर्वस्मै कदा सिद्ध्यति? यदा भवान् सूत्रस्य अर्थं वदिष्यति अदन्तात् सर्वनाम्नः परस्य इति वदिष्यति चेत् परम सर्वस्मै इत्यस्य सिद्धि भविष्यति। परम सर्व ङे सर्व इदं सर्वनाम अस्ति न वा? अदन्तम् अस्ति न वा? तस्मात् परः ङे अस्ति न वा? तर्हि स्मै भविष्यति। परं भवतु नाम तस्मात् परः अपि ङे प्रत्ययः अस्ति न वा? विहित इत्युक्ते तस्मादेव आगतः, परः इत्युक्ते तस्मात् परः भवेत्, तस्मात् आगतः भवेत् अथवा न भवेत् तत्र आग्रहः न भवति। विहितः अथ च परः इत्यनयोः मध्ये अयमेव भेदः। अवगतं? तस्मात् तदन्तसंज्ञापक्षः अस्माभिः अवश्यं स्वीकर्तव्यः। इत्यत्र सर्व इत्यस्य सर्वनाम संज्ञा नास्ति। संज्ञोपसर्जनी भूतास्तु न सर्वतया, संज्ञोपसर्जनी भूतास्तु न उपसर्जनी भूतास्ति, संज्ञा नास्ति। सर्वम् अतिक्रांतः, सर्वम् अत्र अतिक्रांतार्थे सर्वार्थः विशेषणम् अस्ति। उभयमस्ति, केवल तदंत संज्ञा पक्षा स्वीक्रियते चेत् केवलस्य सर्वनाम संज्ञा भवत्येव। इत्युक्ते तदंत संज्ञा तदंत विधि यदा भवति तदा केवलम् अपि न तिष्ठति, तदंतस्यैव सर्वनाम संज्ञा भवति, केवलस्य व्यपदेशिवद् भावेनैव वक्तव्या। अन्यथा इत्युक्ते अर्थद्वयं सूत्रस्य वक्तव्यं, तदपेक्षा न भवति। केवलस्य त्यक्षति चेत् सर्वस्मै इति प्रयोगः कथम्? हा, तदेव तु उक्तं सर्वादि गण पठित शब्दान्तानि यानि सर्वादीनि तानि सर्वनाम संज्ञानि स्युः। अधुना एकः सर्वशब्दः, एकः परम सर्वशब्दः। तर्हि सर्वादि गण पठित शब्दः सर्वशब्दः, तदन्तः शब्दः परम सर्वशब्दः, तस्य सर्वनाम संज्ञा भविष्यति। सर्वशब्दस्य कथं? तर्हि व्यपदेशिवद्भावेन सोपि सर्वान्तः अस्ति, अतः तस्यापि सर्वनाम संज्ञा भवति, तेन परम सर्वस्मै सर्वस्मै इत्यनयोः प्रयोगयोः सिद्धि भवति। केवल पक्षः नास्त्येव, तदन्तस्य भवति, सर्वादिगणपठिते व्यपदेशिवद्भावेन तदन्ततां स्वीकृत्य सर्वनाम संज्ञा भवति इत्यनेन वारणम्। हाँ, तत्रापि क्लेशः स्यात्। अवगतम्? अधुना पश्यन्तु, यथा परम सर्व इत्यस्य सर्वनाम संज्ञा प्राप्ता तथैव अतिसर्व इत्यस्यापि सर्वनाम संज्ञा प्राप्ता, द्वयोः अपि सर्वनाम संज्ञा प्राप्ता न वा? अधुना पश्यतु, भवन् मित्रम् अस्ति, तस्य नाम
सर्व इति तस्य चतुर्थे विभक्तौ किम रूपम सर्वाय सर्वस्मै भवति वा कुतः तर्हि अस्माभिः तत्र वार्तिकं कृतं संज्ञोपसर्जनी भूताः ये सर्वादयः भवन्ति ते सर्वादयः न भवन्ति सर्वादिगणे संज्ञावाचकाः सर्वादयः पठिताः न सन्ति उपसर्जनी भूताः सर्वादयः तत्र न सन्ति अति सर्व इत्यत्र अधुना यः सर्वशब्दः अस्ति सः उपसर्जनी भूतः अस्ति सः अतः तत्र सर्वादित्वमेव नास्ति सर्वादित्वमेव तत्र एवं च अति सर्व इति शब्दः सर्वादि गण पठित शब्दान्तः नास्ति तत्र तु मुख्यः अस्ति सर्वशब्दः परम सर्वः अत्र सर्वार्थे एव परमार्थः विशेषणम् अस्ति सर्वार्थः कुत्रापि विशेषणं नास्ति अवगतम् उपसर्जनम् इत्यस्य सामान्यः अर्थः विशेषणम् अवगतम् तर्हि एते त्रयः पक्षाः मनसि स्थापनीयाः चत्वारि सूत्राणि सन्ति जसहसि पुनः एतेषाम् अर्थः कथं वक्तव्यः अस्ति अदन्तात् अङ्गात् परस्य क्रमेण वदन्तु जसः स्थाने सी स्यात् अदन्तात् अङ्गात् परस्य सर्वनाम्नः विहितस्य जसः स्थाने सर्वनाम्नः स्म इत्यस्य अर्थः परयो आमि सर्वनाम्नः श्रुट इत्यस्य एवमेव समेषाम् अर्थः समानः एव अस्ति कश्चिद् यदि विपरीतं वदति एवं चिन्तयन्तु अङ्गात् परस्य अङ्गात् अदन्तात् सर्वनाम्नः विहितस्य जसः स्थाने सी स्यात् तर्हि ते इति प्रयोगस्य सिद्धिः न स्यात् सः तौ ते इति भवति न वा तर्हि कस्मात् जस आगच्छति तत् त्यत्तद् अस्ति न वा तद् जस् तर्हि जस् प्रत्ययः अदन्तात् सर्वनाम्नः विहितः अस्ति अथवा हलन्तात् सर्वनाम्नः विहितः अस्ति हलन्तात् सर्वनाम्नः विहितः अस्ति न वा अस्माभिः कः अर्थः कृतः अदन्तात् सर्वनाम्नः विहितस्य अङ्गात् परस्य जसः स्थाने तर्हि तद् जस् अत्र जस् प्रत्ययः अदन्तात् सर्वनाम्नः विहितः नास्ति अङ्गात् परः तु अस्ति किन्तु अदन्तात् सर्वनाम्नः विहितः अतः सी न स्यात् अतः विपरीतं न वक्तव्यं किं वक्तव्यमस्ति अदन्तात् अङ्गात् परस्य सर्वनाम्नः विहितस्य जसः स्थाने तर्हि तद् जस् इति जातम् अधुना तदिति सर्वनाम अस्ति न वा तस्मादेव विहितः अस्ति जस् किन्तु अधुना अङ्गम् अदन्तं नास्ति अतः आदौ त्यदादिनामः इत्यनेन अत्वं कुर्वन्तु अत्वं कृतं ता जस् अधुना अङ्गं किम् अस्ति ता अस्ति तदन्तमस्ति न वा तस्मात् परः जस् अस्ति पुनः सर्वनाम्नः विहितः अपि जस् अस्ति न वा आगतस्तु सर्वनाम्नः एव अस्ति तत्र विषयसप्तमी न स्वीकर्तव्या विषय औपश्लेषिकाधिकरणे एव सप्तमी स्वीकर्तव्या अवगतम् तर्हि एतेषां सूत्राणाम् अयमेव अर्थः अस्माभिः वक्तव्यः अस्ति अत्र कथञ्चित् वारणं स्यात् अन्यत्र दोषस्य आपत्तिः अस्ति अतः
सूत्रस्य चतुर्णामपि सूत्राणां तुल्यः एव अर्थः अस्ति। अत्रैव विरमामः। किम्? विहितत्वं किं भवति? यदा आगच्छति तदा तद् विहितत्वं भवति। अदन्तात् अङ्गात् विहितम् इति उच्यते चेत् त्यद् इत्यस्मात् तद् इत्यस्मात् जस् आगच्छति। यदा जस् प्रत्ययः आगतः तदा तद् अदन्तं नासीत्। अनन्तरं भवतु चेत् भवतु नाम तस्मात् सः विहितः नास्ति। तद् योजनीयं, तत् अतः एव प्रौढमनोरमा पठ्यते। तदर्थम् एव वयं प्रौढमनोरमां पठामः। इत्युक्ते किमर्थं न योजयति तद् अस्माभिः किञ्चित् मनसि चिन्तनीयं। यदि पश्यतु तर्कसङ्ग्रहे पृथिव्या लक्षणं किम् उक्तं? गन्धवती पृथिवी। किन्तु तत्र तु दोषः अस्ति न वा? अतः तस्य परिष्कारः क्रमेण कर्तव्यः। परिष्कृतमेव वदिष्यति चेत् वयं बुद्धिव्यापारं न करिष्यामः। अतः तथा लिखन्ति। नमः सर्वेभ्यः। तर्हि अत्रैव विरमामः।